नमस्कार मित्रों, मैं आपका पंडित सुशील शर्मा, जो मैं आपको यूट्यूब चैनल की ओर से मैं एक जानकारी महत्वपूर्ण दूंगा, जो आप इसे समझ सकते हैं, सीख सकते हैं। जैसे हम कोई जॉब वगैरह करवाते हैं, जैसे कि आप कोई भी जॉब करा रहे हैं, वो जॉब किस तरह से हो रहा है और जॉब कराया तो उसका फल क्यों नहीं मिलता है, क्योंकि हम पूरी विधि विधान से वो कार्य नहीं करते हैं, जो मैं आज आपको बहुत ही बारीकी से समझाऊंगा और आप इसे समझ सकते हैं। जैसे कि मान लो आप कोई महामृत्युंजय जब जाप करवा रहे हैं और उसकी हम विधि से कार्य नहीं कर रहे हैं, तो वो हमारा पूर्ण नहीं होएगा। तो उसके मैं वीडियो माध्यम से आपसे ये आज जिक्र करूँगा कि हम ये जो जाप जपते हैं किस तरह से करते हैं, इन्हें शुद्ध कैसे किया जाता है, इनका क्या हमें प्रभाव मिलता है। मैं इसे आप बड़े स्पष्ट समझ सकते हैं और सीख सकते हैं। जैसे कि हम मान लो महामृत्युंजय जप विधि के द्वारा जैसे हम कार्य करते हैं, वो कैसे करते हैं मैं बताता हूँ, आप सीखें। पहले तो हम पवित्र स्थान करते हैं, उसके बाद आचमन प्राणायाम वगैरह का संकल्प आदि करते हैं। उसके बाद उपरांत हम क्या कार्य करते हैं, आचमन्ये प्राणायाम देशो कालो श्रुतिकातम ओम मम आत्ममम श्रुति स्मृति पूर्णं फलम प्रत्यर्थे मम अमुम जमनमस्येव शरीरं पीड़ा परिवह द्वारा संज्ञारोग्य इत्यर्थे श्री महामृत्युंजय देवता प्रत्यय अमुक संख्या परममिति श्री महामृत्युंजय मंत्र जप महे करिष्ये। इस प्रकार संकल्प छोड़ने के बाद हम ऋग्यादि जो पढ़ते हैं वो हम करते हैं और उसके बाद हम ये विधि फिर द्वारा स्टार्ट करते हैं। ओम अस्य श्री महामृत्युंजय मंत्रस्य वशिष्ठ ऋषि श्री महामृत्यु रुद्रो देवतानुष्छन्दः ओम ह्रीं क्लीं बीजं यु शक्ति सा कीलकं महामृत्युंजय प्रत्यते जपे विनियोगः। यानी कि हम उन देवताओं को जिसका भी हम जाप कर रहे हैं उसी का नाम, उन्हीं देवी देवताओं का नाम लेते हैं। ये इस तरह से विधि बोलते हैं। ओम वष्टे सारे नमः शिष्याय ओम अनुच्छंदसः नमो मुखे ओम श्री महामृत्युंजय नमो हृदय ओम ओम बीजाय नमो गो ओम ओम जूशक्त्याय नमः पादाय सकीलकाय नमः सर्वादेजो अतः करानानासम ओम। फिर इसके बाद ओम त्र्यंबकुम अनुष्ठा भावयः नमः ओम यजामहे तीर्थनाभ्यां नमः ओम सुगंधि पुष्टिवर्धनम मध्याममाद्यां नमः ओम उर्वारुक्मि बंदनाम अनामिकाभ्यां नमः ओम मृत्युमोक्षे कनिष्ठा भाव्यः ओम नमः ओम मामृतात् करतलं कनिष्ठातां नमः। इसके अर्थात अर्थ हृदय आदि संन्यास वगैरह जो करते हैं हम, वो कैसे करते हैं। ओम भूजाशाह हृदयाय नमः ओम भूर्वः स्वाहा शीर्षो स्वाहा ओम त्र्यंबकं यजामहे सुगंधि पुष्टिवर्धनं वर्धनं समाखाये वष्टः ओम उर्वारुक्मे बंधनां कब्जाहूयाहूं ओम महामृत्युमोक्ष मां तात नेत्रायायं गोष्ठम ओम स्वाहा ओम भुवाहा भू स्वाहा जुहा ओम त्र्यंबकम आशय फट ओम भुर्वहा सर्वोमति दिग्बधा। यानी इसके उपरांत हम जो भी कार्य करते हैं या सीखते हैं तो वो हम इस तरह से करते हैं, आप बड़े स्पष्ट समझ सकते हैं। यानी पुष्प वगैरह लेकर महामृत्युंजय रुद्र का ध्यान करते हुए भगवान शिव का जो हम आराधना करते हैं। और पहली दूसरी बात मैं दर्शकों आपसे ये बताना चाहता हूँ, जो हम महामृत्युंजय जप वगैरह करते हैं वो हमें घर में नहीं कराना चाहिए। जहाँ भी भगवान शंकर भगवान का शिवलिंग होता है वो वहीं होता है, उसका फल हमें प्राप्त वहीं होता है। जैसे कुछ व्यक्ति घर वगैरह करा लेते हैं वो घर में नहीं होते हैं, कुछ जाप घर में नहीं होते, और ये जो जाप वगैरह होते हैं वो मंदिरों में होते हैं, इसका हमें फल मिलता है। ये हम जहाँ शिवलिंग स्थापित होता है ये कार्य विधि हम वहीं करते हैं। जो घर के निकट हो तो वो हमारा, जैसे फिर कहते हैं कि हमने जाप कराए थे कुछ ऐसा हुआ वो, तो इसीलिए हमें उसका फल नहीं मिल पाता है। अब अरुण कमलं क्रांति सर्वाधुनी राजमानवाह कर कलितिकपालमः सक्षमालावाहादानमहाकलक्षात्मतः पुंशूलहस्तावं ज्वालवन्तं त्रियाणां विन्देवा वन्दे मृत्युमये समाः चन्द्रोदासातिः मूर्धजं सुरपतिमं पीयूषपात्रं महिदं हस्तभावे जयेन्द्र दशततुः दिव्यमामलम्बहास्यासपशुरुममः सूर्यानादिदिनविलोचनमः तर्कल्तलयाः वाक्षाससूत्रा कुर्याशाः कुशाहं भोजं विपातमाक्ष्यां सुपशुपतिः मृत्युजयं ते संरेहाः हस्ताभाकल्लषादात्युम्रतराशेरालवयतामः शिरोः दाभ्यां दोदतो मृगाशावाले दभाभ्यामहवन्तं परमः अन्यकानाष्टवारुदो यदाष्टुमृतं घटमं कैलाशकान्तं शिवं स्वतवो जगतं वानवेणुमुकुटं देवं त्रिनेते भजेः। यानी कि इसके उपरांत करने के बाद हम महामृत्युंजय मंत्र कैसे जपते हैं। वर्णात्मक महामृत्युंजय मंत्र इस तरह से है, इसे हम करते हैं। ओम भुआ ओम भुआ ओम भुआ ओम भुआ। जैसे कि हम एक एक शब्द को हम इस तरह से बोलते हैं, जैसे ओम भू ओम भुआ ओम स्वाहा ओम त्र्यंबकं यजामहे सुगंधि पुष्टिवर्धनम उर्वारुक्मि बंधनान् मृत्युमोक्षे मामृतात्। तो उसके उपरांत हम क्या बोलते हैं? ओम स्वाहा ओम भुआ ओम भू ओम, इस तरह से। फिर मैं आपको बताता हूँ। ओम स्वाहा ओम भुआ ओम भू ओम, इस तरह से हमारा पूर्ण मंत्र होता है। इसके उपरांत हम वर्णात्मकम मृत्ता सजीवनम मंत्र बोलते हैं। वो कैसे बोलते हैं हम वो सीख सकते हैं। ओम हूं जू स्वाहा ओम भूर्भुवः स्वाहा ओम त्र्यंबकं यजामहे सुगंधिः पुष्टिवर्धनम् उर्वारुक्मिं बन्धां मृत्युमोक्षे मां तातसेयया मां तातसे। ओम स्वाहा ओम भुआ भू ओम सा जू होम, ये हमारा पूर्ण मंत्र होता है। फिर मैं आपको बताता हूँ। ओम हूं जूं स्वाहा ओम भूर्भुवः ओम स्वाहा ओम त्र्यंबकं यजामहे सुगंधि पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्युमोक्षे मामृतात्। ओम स्वाहा भुआ भू ओम सा जू होम, इस तरह से हमारा पूर्ण मंत्र होता है। अब हम बोलते हैं शुक्रोपाशित मृत संजीवनी मंत्र बोलते हैं। उसके उपरांत जैसे तंत्र सार बोलते हैं, जैसे हम कैसे बोलेंगे? ओम तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि, यानी कि पूर्ण नहीं बोलना है इसे, हम सिर्फ इतना ही बोलेंगे। ओम तत्सवितुर्वरेण्यं त्र्यंबकं यजामहे सुगंधि पुष्टिवर्धनम् वर्धनम भागो देवस्य धीमहि उर्वारुक्मि बन्धनान् योन प्रचोदयात् मुक्ति मोक्षे माम तात। उसके उपरांत हम वर्णमात्मक शुक्राराधित महामृत्युंजय मंत्र बोलते हैं। वो कैसे बोलते हैं? ओम होम ओम जू ओम साह ओम भू ओम भुवा ओम स्वाहा ओम त्र्यंबकम यजामहे सुगंधि पुष्टि वर्धनम उर्वारुकमिव मृत्युमोक्षे मामृतात्। ओम स्वाहा ओम भुवा ओम भू ओम सा ओम जू ओम होम। जप करने के बाद उत्तर न्यास पूर्वत करके प्रार्थना करते हैं। वो कैसे करते हैं? गुहाति गुहापो गोप्तातं वाग्राणास्माकृतं जपमं वा सिद्धिभवतु मे देवात्या प्रसादानुदानु महेश्वरा। महामृत्युजय महारुद्र त्राहिमा शरणागतम जन्म मृत्यु जरा रोगो पीड़िता कर्म बंधने प्रार्थना कर एक आचमन जल छोड़ दें। और उसके उपरांत हम किस तरह से करते हैं, ये विधि हम आपसे पहले ही बताई थी। आराध में अनेक महामृत्युजय जन जो हमारी संख्या जितनी भी हम कर रहे हैं, यानी कि जपा संख्या कर्णामा कर्मणाश्री महामृत्युजगा व्याता मृत्यु प्रचतम जपा का दशांश हवन हम अच्छी तरह शुद्धिकरण कर लें और उसका हवन करने के बाद हम शुद्ध चीज़ों से इसका हम पुष्टि करते हैं। इस तरह से हम महामृत्युंजय मंत्र वगैरह जो जाप वगैरह पंडित करते हैं वो इस तरह से करना है। पहले शुद्धि करनी चाहिए, एकक मन एकक शब्द का एक एक अक्षर का हमें शुद्धिकरण करना चाहिए। उसके उपरांत हम ये महामृत्युंजय जो हमारा जाप वगैरह है हमें इस तरह से उपरांत करना चाहिए, जिससे हमारा सफल होता है। और उसी विधि द्वारा हम ये जाप कर सकते हैं। और राधे राधे दर्शकों, यदि कोई जाप करना हो, किसी तरह का कोई मंगल भारी हो, बुध हो, चंद्रमा हो या शनि भारी हो, राहु केतु के, ये सब अलग अलग इनके मंत्र हैं, इससे हम उपाय कर सकते हैं। और इनके सबके अलग अलग संख्याएं होती हैं, उस हिसाब से हम जाप करते हैं। आज के लिए राधे राधे, धन्यवाद।